शिवैस्वानरमयीम् निषण्णाम् षण्णामप्युपरि कमलानाम् तव कलाम् महापद्माटव्याम् मृदितमलमायेन मनसा महान्तप्यन्तो दधति परमाह्लादलहरिम् भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतम् वाञ्छन् कथयति भवानि त्वमिति यः तदैव त्वम् तस्मै दिससि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्रस्फुटमकुटनैराजितपदा त्वया हृत्वा वामम् वपुरपरितृप्तेन मनसा शरीरार्थम् शम्भोः अपरमपि सङ्के कृतमभूत् यदेतत्त्वद्रूपम् सकलमरुनाभम् त्रिनयनम् कुचाभ्यामानम्रम् कुटिलसशि चूडालमकुटम् जगत्सूते धाता हरिरवति तिरस्कुर्वन्वेतत् स्वमपि वपुरीसस्तिरयति सदा पूर्वः सर्वम् तदितमनुगृह्णाति च शिवः तवाज्ञा भक्षणचलितयोर्भ्रूलतिकयोः त्रयाणाम् पूजा पूजा तव चरणयोर्या विरचित तदा हि त्वत्पादो त्वह मणिपीठस्य निकटे स्थिता ह्येते सस्वत् मुकुलितकरो त्वम् समकुटाः विरञ्चैः पञ्चत्वम् व्रजति हरिराप्नोति विरतिम् विना सुीनासो भजति धन दोयाति निधनम् वितन्द्री माहेन्द्री विततिरपि सम्मीलित दृश महासंहारेऽस्मिन् विहरति सति त्वत्पतितिरस जपो जल्पः शिल्पम् सकलमपि मुद्रा विरचना गतिप्रादक्षिण्यक्रमणमसनाद्याहुति विदेहे प्रणामः संवेशः सुखमखिलमात्पार्पणदृश सपर्यापर्यायः तव भवतु यन्मे विलसितम् सुधामप्यास्वाद्य प्रतिभय जरा विपद्यन्ते कराळं यक्ष्वेळम् कबलि तव तत्कालकलना न शम्भोस्तन्मूलम् तव जननि ताटङ्कमहिमा किरीटं वैरिजम् परिहर पुरः कैटबभिदः कठोरे कोटीरे स्खलसि जहिजम् प्रणम्रेष्वेतेषु प्रसभमुप यात् या तस्य भवनम् भवस्याभ्युक्तानि तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभिः भी। घृणिभिरणि माद्याभिरभितो निषेव्ये नित्ये त्वाम् अहमिति सदा भावयति यः र्यम् तस्य त्रिनयन समृद्धिम् तृणयतो महासंवर्ताग्निः विरचयति नीराजन विधिम्